महाकवि कालिदास प्रणीतं रघुवंश महाकाव्यम्। अथ प्रथमः सर्गः मंगलाचरणम्। वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। क्व सूर्यप्रभवो वंशः क्व चाल्पविषया मतिः तितिर्षुर्दुस्तरं मोहात् उडुपेनास्मि सागरम्। मन्दः कवियशः प्रार्थी गमिष्याम्युपहास्यताम् प्रांशुलभ्ये फले लोभात् उद्बाहुरिव वामनः। अथवा कृतवाग्द्वारे वंशस्मिन् पूर्वसुरिभिः मणौ वज्र समुत्कीर्णे सूत्रस्य वास्ति मे गतिः। सोऽहमा जन्मा शुद्धाना मा फलोदय कर्मणाम् आसमुद्रक्षितीशाना मानाकरथ वर्त्मनाम्। यथा विधि हुताग्नीनां यथा कामार्चितार्थिनां यथा पराधदण्डानां यथा कालप्रबोधिनां त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां। शैशवेभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगिनान्ते तनुत्यजाम्। रघूणामन्वयं वक्ष्ये तनुवाग्विभवोऽपि सन् तद्गुणैः कर्ममागत्य चापलाय प्रचोदितः। तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते यज्ञो विशुद्धिश्यामिकापि वा। वैवस्वतो मुनिर्नाम माननीयो मनीषिणाम् आसीन्महीक्षितामाद्यः प्रणवश्छन्दसामिव। तदन्वये शुद्धिमतिः प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दु रिन्दु क्षीरनिधाविव। व्यूढोरस्को वृषस्कन्धः शालप्रांशुर्महाभुजः आत्मकर्मक्षमं देहं क्षात्रो धर्म इवाश्रितः। सर्वातिरिक्तसारेण सर्वतेजोभिभाविना स्थितः सर्वोन्नतेनोर्विं क्रान्त्वा मेरुरिवात्मना। आकारसदृशप्रज्ञः प्रज्ञया सदृशागमः आगमैः सदृशारम्भः आरम्भसदृशो
विशोदयः भीमकान्तैर्नृपगुणैः स बभूवोपजीविनाम् अदृश्यश्चाभिगम्यश्च यादो रत्नैरिवाणवः रेखामात्रमपि क्षुण्णा दामनोर्वर्त्मनः परम् न व्यतीयोः प्रजास्तस्य नियन्तुर्नेमिवृत्तयः प्रजानामेव भूत्यर्थं सताभ्यो बलिमग्रहीत् सहस्रगुणमुत्रष्टो मा दत्ते हि रसं रविः सेनापरिच्छदस्तस्य द्वयमेवार्थसाधनम् शास्त्रेष्वकुण्ठिता बुद्धिर्मौर्वी धनुषि चातता तस्य संवृतमन्त्रस्य गूढाकारेङ्गितस्य च फलानुमेयाः प्रारम्भाः संस्काराः प्राक्तना इव जुगोपात्मानमत्रस्तो भेजे धर्ममनातुरः अग्रिद्नुराददे सोऽर्थम् असक्तः सुखमन्वभूत् ज्ञाने मौनं क्षमा शक्तौ त्यागे श्लाघा विपर्ययः गुणागुणानुबन्धेत्वात् तस्य सप्रसवा इव अनाकृष्टस्य विषयैर्विद्यानां पारदृश्वनः तस्य धर्मरतेरासीद् वृद्धत्वं जरसा विना प्रजानां विनयाधानात् रक्षणात् भरणादपि स पिता पितरस्तासां केवलं जन्महेतवः स्थित्यै दण्डयतो दण्ड्यान् परिणेतुः प्रसूतये अप्यर्थकामौ तस्यास्तां धर्म एव मनीषिणः दुदोहगाम स यज्ञाय शस्याय मघवादिवं सम्पद्विनिमयेनोभौ दधतुर्भुवनद्वयम् न किला नुययोस्तस्य राजानो रक्षितुर्यशः व्यावृत्ता यत् परस्वेभ्यः श्रुतौ तस्करता स्थिता द्वेष्योऽपि सम्मतः शिष्टस्तस्यार्थस्य यथौषधम् त्याज्यो दुष्टः प्रियोऽप्यासे दङ्गुलीवोरगक्षता तं वेधा विदधे नूनं महाभूतसमाधिना तथा हि सर्वे तस्या सन्परार्थैकफला गुणाः सवेलावप्रवलयां परीक्षीकृतसागरम् अनन्यशासनामूर्वीं शशासैकपुरीमिव तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजां पत्नी सुदक्षिणेत्यासीद् अध्वरस्येव दक्षिणा कलत्रवन्तमात्मानम् अवरोधे महत्यपि तया
लक्ष्म्या च वसुधाधिपः तस्यामात्मानुरूपायाम् आत्मजन्मसमुत्सुकः विलम्बितफलैः कालं सनिनाय मनोरथैः सन्तानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्वी सचिवेषु निचिक्षिपे अथाभ्यर्च्य विधातारं प्रयतौ पुत्रकाम्ययां तौ दम्पती वसिष्ठस्य गुरोर्जगमतुराश्रमम् स्निग्धगम्भीरनिर्घोषम् एकं स्यन्दनमास्थितौ प्राविशेण्यं पयोवाहं विद्युदैरावताविव मा भूदाश्रमपीडेते परिमेयपुरः सरौ अनुभावविशेषात्तु सेनापरिवृताविव सेव्यमानौ सुखस्पर्शैः शालनिर्यासगन्धिभिः पुष्परेणोत्किरैर्वातैः आधूतवनराजिभिः मनोभिरामः शृण्वन्तौ रथनेमिस्वनोन्मुखैः षडज संवादनिकेका द्विधा भिन्ना शिखण्डिभिः परस्पराक्षे सादृश्यम् अदूरोज्झिजुतवर्त्मसु मृगद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु श्रेणिबन्धा द्वितन्वद्भिः अस्तम्भामतोरणस्त्रजम् सारसैः कलनिर्ह्रादैः क्वचिदुन्नमिताननौ पवनस्यानुकूलत्वात् प्रार्थना सिद्धिशंसिनः रजोभिस्तुर्गोत्कीर्णैः अस्पृष्टालकवेष्टनौ सरसेश्वरविन्दानां विचिवीक्षोभशीतलम् आमोदमुपजिघ्रन्तौ स्वनिःश्वासानुकारिणम् ग्रामेष्वात्मविसृष्टेषु योपचिह्नेषु यज्वनाम् अमोघाः प्रतिगृह्णन्तौ अर्घ्यानुपदमाशिषः हयङ्गवीणमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनां काप्यभिख्यातयोरासीत् व्रजतोः शुद्धवेषयोः हिमनिर्मुक्तयोर्योगे चित्राचन्द्रमसोरिव तत्तद्भूमिपतिः पत्न्यै दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधेन बुधोपमः स दुष्प्रापयशाः प्रापत् आश्रमं शान्तवाहनः सायं संयमिनस्तस्य महर्षेर्महिषी सखः वनान्तरादुपावृत्तैः समेत्कुशफलाहरैः पूर्यमाणादृश्याग्ने प्रत्युद्यातैस्तपस्विभिः
आकीर्णं ऋषिपत्नीनाम् उटजद्वाररोधिभिः अपत्यैरिव निवार भागधेयोचितैर्मृगैः सेकान्ते मुनिकन्याभिस्तत्क्षणोचितवृक्षकम् विश्वासाय विहङ्गानाम् आलवालाम्बुपायिनाम् आतपात्यय संक्षिप्त निवारासु निषादिभिः मृगैर्वर्तितरो मन्थम् उटजाङ्गनभूमिषु अभ्युत्थिताग्निपिशुनैः अतिथीनाश्रमोन्मुखान् पुनानं पवनोद्धूतैर्धूमैराहुतिगन्धिभिः अथ यन्तारमादिश्य धूर्यान् विश्रामयेति सः तामवारोहयत्पत्नीं रथादवततार च तस्मै सभ्याः सभार्याय गोप्त्रे गोप्ततमेन्द्रियाः अर्हणामर्हते चक्रुर्मुनयो नयचक्षुषे विधेह सायन्तनस्यान्ते सददर्श तपोनिधिम् अन्वासितमरुन्धत्या स्वाहयेव हविर्भुजम् तयोर्जगृहतुः पादान् राजा राज्ञी च मागधी तौ गुरुपत्नी च प्रीत्या प्रतिननन्दतुः तमातिथ्यक्रिया शान्ता रथक्षोभ परिश्रमम् पप्रच्छ कुशलं राज्ये राज्याश्रममुनिं मुनिः अथाथर्वनिधेस्तस्य विजितारिपुरः पुरः अर्थ्यामर्थपतिर्वाचा माददे वदतां वरः उपपन्नं ननु शिवं सप्तस्वङ्गेषु यस्य मे दैवीनाम मानुषीणाम च प्रतिहर्ता त्वमापदाम् तव मन्त्रकृतो मन्त्रैर्दूरात् प्रशमितारिभिः प्रत्यादिश्यन्त्य इव मे दृष्टलक्ष्यभिदः शराः हविरावर्जितं होतस्त्वया विधिवदग्निषु वृष्टिर्भवति सस्यानाम् अवग्रहविशोषिणाम् पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीयाः प्रजास्तस्य हेतुस्त्वद्ब्रह्मवर्चसम् त्वयैवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिनां सानुबन्धा कथं न स्युः सम्पदो मे निरापदः किन्तु वध्वां तवैतस्याम् अदृष्टसदृशप्रजं नामामवति सद्विपा रत्नसूरपि मेदिनी नूनं मत्तः परं वंश्याः पिण्डविच्छेददर्शिनः न प्रकामभुजः श्राद्धे स्वधा संग्रह तत्पराः मत्
परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णम् उपभुज्यते सोऽहमित्य विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च प्रकाशश्च लोकालोकः इवाचलः लोकान्तर सुखं पुण्यं तपोदानसमुद्भवम् सन्तति शुद्धवंश्या हि परत्रेह च शर्मणे तया हीनं विधातर्मां कथं पश्यन्न दूयसे सिक्तं स्वयमेव स्नेहाद बन्ध्यमाश्रमवृक्षकम् असह्यपीडं भगवन् ऋणमन्त्यमवेहि मे अरुन्तुदमिवालानम् अनिर्वाणस्य दन्तिनः तस्मान्मुञ्चे यथा तात संविधातुं तथार्हसि इक्ष्वाकुणां दुरापेर्थे त्वदधीना हि सिद्धयः इति विज्ञापितो राज्ञा ध्यानस्ते मितलोचनः क्षणमात्रमृषेस्तस्थौ सुप्तमीन इव हृदः सोपश्यत प्रणिधानेन सन्ततेः स्तम्भकारणं भावितात्मा भुवो भर्तुरथैवं प्रत्यबोधयत् पुरा शक्रमुपस्थाय तवोर्वीं प्रतियास्यतः आसीत् कल्पतरुच्चाया माश्रिता सुरभिपथि धर्मलोप भयाद्राज्ञी मृतुस्नातामिमां स्मरन् प्रदक्षिणक्रियार्हायां तस्यां त्वं साधुनाचरः अवजानासि मां यस्माद् अतस्तेन भविष्यति मत्प्रसूति मनाराध्य प्रजेति त्वां शशापसा सशापो न त्वया राजन् न च सारथिना श्रुतः न दत्याकाशगङ्गाया स्रोतस्युत्तामदिग्गजे ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्या पूजा व्यतिक्रमः हविषे दीर्घसत्रस्य सा चेदानीं प्रचेतसः भुजङ्गपिहितद्वारं पातालमधितिष्ठति सुतां तदीयां सुरभेः कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीकः प्रीता कां दुधाहि सा इति वादिन एवास्य होतुराहुतिसाधनम् अनिन्द्या नन्दिनी नामा धेनुराववृते वनात् ललाटोदयमाभुग्नं पल्लवस्निग्धपाटला बिभ्रति श्वेतरोमाङ्कं सन्ध्येव शशिनं नवम् भुवं कोष्णेन कुण्डोऽग्नि मेध्येनावभृतादपि प्रस्नवेनाभिवर्षन्ते वत्सालोकप्रवर्तिना
रजः कणैः खुरोद्धूतैः स्पृशद्भिर्गात्रमन्तिकात् तीर्थाभिषेकजां शुद्धे मा दधाना महीक्षितः तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञस्तपोनिधिः याज्यमाशंसिता वन्ध्या प्रार्थनं पुनरब्रवीत् अदूरवर्तिनीं सिद्धिं राजन् विगणयात्मनः उपस्थितेयं कल्याणी नान्निकीर्तिते वयत् वन्यवृत्तेरिमां शश्वत् आत्मानुगमनेन गां वेद्यामभ्यसनेनेव प्रसादयितुमर्हसि प्रस्थितायां प्रतिष्ठेथाः स्थितायां स्थितिमाचरेः निषण्णायां निषीदस्यां पीताम्भसि पिबेरपः वधुर्भक्तिमती चैनाम् अर्चितामात्तपोवनात् प्रयता प्रातरन्वेतो सायं प्रत्युद्व्रजेदपि इत्यप्रसादादस्यास्त्वं परिचर्या परो भव अविघ्नमस्तु ते स्थेयाः पितेव धूरि पुत्रिणां तथेति प्रतिजग्राह प्रीतिमानसपरिग्रहः आदेशं देशकालज्ञः शिष्यः शासितुरानतः अथ प्रदोषे दोषज्ञः संवेशाय विशाम्पतिं सुनु सुनृतवाक्स्रष्टुर्विससजोर्जितश्रियं सत्यामपि तपः सिद्धौ नियमापेक्षया मुनिः कल्पवित् कल्पयामास वन्यामेवास्य संविधां निर्दिष्टां कुलपतिना सपर्णशाला मध्यास्य प्रयतपरिग्रहद्वितीयः तच्छिष्याध्ययननिवेदितावसानां संवेष्टः कुशशयने निशां निनाय इति प्रथमः सर्गः।